ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्दशः पाठः गतपाठः प्रवृत्तः। तस्मिन् चतुर्दशे पाठे सर्वादौ वयं तत्र सूत्रं पठितवन्तः अमिपूर्वः इति। तस्य अर्थः दृष्टः यत् अकोम्यचिपरतः, नाम अकः परतः यदा तादृशः अं भवति, यः अजादिः, वस्तुतः अजादिरेव भवति, परन्तु अचीति अनुवर्तनं तु प्रकृते विशेषणप्रयोजनेन स्वीकृतं भवति इत्यपि अस्माभिः दृष्टं। किमुक्तम्? अकोम्यचिपरतः पूर्वरूपमेकादेशः स्यात् इति। रामम् इति रूपं तत्र सिद्धं भवति। ततः द्विवचने रामौ अर्थात् द्वितीयाविभक्तेः द्विवचने रामौ इत्येव रूपं साधितं। बहुवचने ततः रामान् इति रूपसाधनायै सर्वादौ तत्र रामशब्दात् यः जस् इति प्रत्ययः क्रियते तस्य तत्र क्षन्तव्यः शस् इति यः प्रत्ययः क्रियते बहुवचने तस्य यः शकारः तस्य इतसंज्ञत्वात् लोपः भवतु, तदर्थं तस्य इतसंज्ञाविधायकं सूत्रम् अपि अस्माभिः पठितं लशक्वतद्धिते इति। ततः सूत्रान्तरम् अस्माभिः पठितं, नाम राम अस् इत्यवस्थायां प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घः कृतः। पूर्वसवर्णदीर्घानन्तरं तत्र तस्मात् छसोनः पुंसि इति सूत्रम् अस्माभिः पठितं। कृतपूर्वसवर्णदीर्घात् परः यः शसः सकारः सः तस्य सकारस्य नकारादेशः भवति इति तस्य अर्थः अस्माभिः दृष्टः। रामान् इति रूपं च तत्र अस्माभिः साधितं। ततश्च तत्र विशिष्टाः व्याख्यागताः विचाराः अपि पठिताः। दीर्घात् नाम तस्मात् नाम इत्यनेन दीर्घात् इत्यस्यैव अर्थः यदि स्वीक्रियेत तर्हि दीर्घात् परस्य सकारस्य नत्वं भवति इति यदि कथयामः तर्हि औतोंशसोः इत्यनेन सूत्रेण गो अस् इत्यवस्थायाम् ओकारस्य आकारः भवति, नाम अत्र ओ अपि च अ अनयोः स्थाने आकारः इति भवति, गास् इति भवति। तर्हि दीर्घात् अत्र आकारात् परतः विद्यमानस्य सकारस्यापि नकारादेशः स्यात्। गान् इति अनिष्टः प्रयोगः स्यात्, तत्तु न भवेत् इति एतदर्थं तत्र कृतपूर्वसवर्णदीर्घादित्येव उच्यते इति विशिष्टः कश्चन व्याख्यागतः। मूले अनुक्तः अपि विचारः अस्माभिः अधिकस्पष्टतायै पठितः, ज्ञातः, श्रुतश्च। ततः तत्र अस्माभिः रामान् इत्यत्र णत्वशङ्काव्याजेन णत्वविधायकं सूत्रं वर्तते आरब्धं, नाम येन णत्वं भवति। तच्च सूत्रम् अस्माभिः अट्कुवाङ्नुं व्यवायेपि इति पठितं पठ्यमानञ्च अस्ति। तत्र अट्कुप्वाङ्नुं व्यवायेपि इत्यस्य सूत्रस्य अस्माभिः अर्थः क्रियमाणः वर्तते। प्रकृते रामान् इत्यत्र यद्यपि अस्य प्रवृत्तिः न भवति, प्राप्तिः भवति, तदादौ एव समर्थव्यं। नाम इदं सूत्रं प्रकृते
न प्रवृत्तं भवति, प्राप्तं भवति। प्राप्तं भवति तस्य प्रकारान्तरेण निवृत्तिः क्रियते। नाम अस्य अत्र अपेक्षा न भवति, प्रकारान्तरेण तस्य निवृत्तिः, नाम अस्य कश्चन निषेधः उच्यते। तर्हि तत्र व्याख्यायां तावत् अस्माभिः एतत् सूत्रं प्रति किं किम् अनुवर्तते इति दृष्टं। सूत्रार्थः तु यद्यपि कर्तव्यः वर्तते। प्रकृते रसाभ्यां नोणः समानपदे इति सूत्रम् अनुवर्तते। तस्मिन् सूत्रे, नाम यस्य सूत्रस्य अत्र अनुवर्तनं भवति तस्मिन् सूत्रे नः इति षष्ठ्यन्तं भवति। एवं खलु? तेन सूत्रेण णत्वं विधीयते, परन्तु रसाभ्याम् अव्यवहितपरस्य एव णत्वं विधीयते। पुष्णाति इति एकम् उदाहरणम् अस्माभिः दृष्टं। प्रकृते तु अग्रे तत्र व्याख्यात्रा उक्तं, गतपाठस्य अन्तिमा पङ्क्तिः इत्थमासीत्, रामेण इत्यादौ अडादिव्यवधाने अपि प्राप्त्यर्थम् इदम् आरब्धम् इति। एतावान् विषयः अस्माभिः कश्चन पूर्वपाठे श्रुतः। अयञ्च प्राक्तनः पाठः 14 पाठः आसीत्। अधुना अजन्तपुल्लिङ्गप्रकरणस्यास्य 16 पाठः तत्र भवति आरब्धः। प्रकृते 16 अस्मिन् पाठे क्षन्तव्यः 15 पाठः, 14 पाठः गतपाठः आसीत्, 15 पाठः एषः आरब्धः भवति। आम्, प्रकृते 15 पाठे व्याख्या यत्र अस्माभिः गतपाठे त्यक्ता ततः अग्रे ग्राह्या वर्तते, परन्तु अग्रिमायाः पङ्क्तेः पठनात् पूर्वं पठितं विषयद्वयम् अस्माभिः अत्र किञ्चिद् दार्ढ्येन इतोपि बुद्धौ स्थापनीयम् अस्ति। अतः तद्विषये आदौ कथयामि। अस्य सूत्रस्य अवगमनाय रसाभ्यां नोणः समानपदे इत्यस्य सूत्रस्य अवगमनस्य अपेक्षा नितान्तं वर्तते। रसाभ्यां पञ्चमी अस्ति, अर्थात् रेफात् षकाराच्च परतः। नोणः अर्थात् तस्मात् परतः यः नकारः भवति तस्य नकारस्य णकारादेशः भवति, अर्थात् णत्वं मूर्धन्यः णकारः भवति। तत्र एकः विशिष्टः विषयः उक्तः, तत्र अवधानं कर्तव्यं सूक्ष्मतया। किमुक्तं? समानपदे इति। समानपदे नाम अखण्डपदे इति। नाम एकस्मिन्नेव पदे इति। समानपदं नाम अखण्डपदत्वम्। अखण्डपदं नाम तदत्र अत्रैव अस्माभिः विषयः सः स्पष्टीकर्तव्यः। अखण्डपदत्वं नाम असमस्तपदम्। यथा राजपुरुषः इति समस्तपदम् अस्ति, अतः खण्डपदत्वम् अस्य वर्तते। अत्र एकं पदं राजा अस्ति, द्वितीयं पदं पुरुषः अस्ति, उभयोः द्वयोः अपि समासः जातः अस्ति। एवं खलु? राजा इत्येतावदेव अखण्डपदत्वं भजते, नाम समानपदं, नाम एकमेव पदं। राजा इत्यत्र इत्यस्य पदस्य निर्माणाय पदान्तरस्य अपेक्षा नास्ति, स्वतन्त्रम् इदम् एकं पदं। पुरुषः इत्यपि स्वतन्त्रम् एकं पदं, परन्तु यदा समासः क्रियते तदा इदं न अखण्डपदं, तदा इदं खण्डपदम् अथवा समस्तपदम् इति। एषा स्पष्टता अत्रैव बुद्धौ कर्तव्या। नाम गतसूत्रे यानि पदानि सन्ति तेषां कः अर्थः अथवा गतसूत्रस्य अर्थः कः तदस्माभिः बुद्धौ सम्यक्तया स्थापनीयम्। समीचीनम्।
ततः समानपदे एव नाम एकस्मिन्नेव पदे रेफात् परे षकाराच्च परे विद्यमानः यः अव्यवहितः नकारः, अव्यवहितः इति अर्थः कुतः आयाति? पञ्चम्याः श्रवणेन। पञ्चमी क्व श्रूयते इति चेत् पञ्चमी श्रूयते रसाभ्यां का परिभाषा उपतिष्ठते? तस्मादित्युत्तरस्य, एवं खलु पञ्चमीनिर्देशेन विधीयमानं कार्यम् अव्यवहितस्य परस्य बोध्यम्, अव्यवहितस्य इत्युक्तं तत्र। अतः रेफात् परतः नकारः यदा अव्यवहितः भवति, मध्ये कोऽपि नापेक्षितः, तदैव तस्य नकारः भवति। अस्मादेव च रेफात् परतः यदा क्षन्तव्यः, यदि षकारात् परतः अयं नकारः यदि भवति तदापि तस्य णत्वं भवति, परन्तु षकारात् परतः एषः नकारः अव्यवहितः एव अपेक्षितः। एवं खलु। तत्र एकम् उदाहरणं ह्यः अपि भवतां पुरतः स्थापितं। तत्र रेफविषये उदाहरणमेकं द्रष्टुं शक्यते। यथा आस्तीर्णं, तत्र तीर्णम् इति एकः प्रयोगः वर्तते। तत्र मूलावस्था का भवति चेत् तीर्णम् इति मूलावस्था भवति। एवं खलु। तत्रापि यदि भवन्तः इतोपि शब्दस्यास्य मूलस्थितिं प्रविशन्ति तर्हि अत्र तृ प्लवनसन्तरणयोः इति धातोः क्तप्रत्ययः क्रियते। समीचीनं। दीर्घतृ इति तृ त इति अवशिष्यते। समीचीनं। तदा अत्र तदेव ऋ इति वर्णस्य स्थाने इदादेशः भवति। तिर् त इकारस्य दीर्घः भवति। तीर् त तकारस्य नकारः नाम क्तप्रत्ययस्य तकारः यः भवति तस्य नकारः भवति। तानि सर्वाणि सूत्राणि अग्रे पठिष्यन्ते अस्माभिः। तस्य नकारः भवति तीर् न इत्यवस्थायां रेफात् परतः अव्यवहितः एषः नकारः वर्तते। एवं खलु। अतः अव्यवहितस्यास्य नकारस्य णत्वं रसाभ्यां नोणसमानपदे इत्यनेन भवति। इति तु उदाहरणं रेफात् परतः यदा अव्यवहितः नकारः भवति तस्य णत्वस्य। इदानीं रेफात् परतः यदा इदानीं षकारात् परतः नकारस्य णत्वस्य उदाहरणं मया ह्यः अपि उक्तं, पुष्णाति। पश्यन्तु, तीर्णमिति अखण्डपदम् अस्ति, अर्थात् असमस्तपदम् अस्ति, खण्डपदं नास्ति। पुष्णाति इत्यपि अखण्डक्रियापदम् अस्ति, एकमेव क्रियापदम्। खण्डपदं नाम एकमेव असमस्तपदम् अखण्डपदम् इति बुद्धौ दृढं स्थापनीयम्। खण्डपदं नाम विभिन्नैः पदैः निर्मितं समस्तपदम् इति अत्र बुद्धौ स्पष्टतया स्थापनीयम्। समीचीनम्। इति तत्र रसाभ्यां नोणसमानपदे इत्यस्य सूत्रस्य अर्थः। तत् समग्रमपि सूत्रमत्र अनुवर्तते। तस्य सूत्रस्य रेफात् परतः नस्य णस्य अथवा षकारात् परतः नस्य णस्य उदाहरणद्वयस्यापि अवगमनस्य नितान्तं तत्र अपेक्षा आसीदेव। अतः तद्मया भवतां पुरतः उपस्थापितम्। अन्यथा अट्कुवाङ्मनम् इत्यत्र ये विचाराः अग्रे आगमिष्यन्ति, शास्त्रीयाः अपि विचाराः, तेषां स्पष्टता कदाचित् क्लेशाय भवति स्म। तन्मा भूत् इति एतदर्थम् आदौ तत्सूत्रमेव स्पष्टीकर्तव्यम्। सम्यक्। व्याख्यात्रा उक्तमासीत्, अव्यवहितः यदा परतः रेफात् वा षकारात् वा नकारः भवति तदा तस्य नकारस्य णत्वं तु रसाभ्यां नोनः समानपदे इत्यनेन एव सिद्ध्यति। परन्तु
कदाचित्। षकारात् परतः अथवा रेफात् परतः एषः नकारः अव्यवहितः नापि भवति। यथा रामेण इति अस्ति। रामशब्दात् तृतीयविभक्तेः एकवचने रामेण इति भवति। प्रक्रियां तु वयम् अचिरेण अत्र प्रकरणे एव अग्रे पठिष्यामः। तर्हि अत्र तु रेफात् साक्षात् परतः नकारः अव्यवहितः नास्ति खलु, वा न वा? अव्यवहितः नास्ति, व्यवहितः अस्ति। कैः व्यवधानं कृतमस्ति? आकारेण, मकारेण, एकारेण, त्रिभिः वर्णैः व्यवधानं कृतम् अस्ति। अतः एषां त्रयाणां वर्णानां सति व्यवधाने अपि रेफात् परतः विद्यमानस्य नकारस्य णत्वं भवतु इति एतदर्थं तत्र अट्कुमानम् इति सूत्रम् आरभ्यते इति उक्तं। समीचीनम्। इदानीं पश्यन्तु, व्याख्यायाः अग्रिमां पङ्क्तिं पश्यन्तु। अस्माभिः पदच्छेदादिकं सर्वं ह्यः अपि दृष्टः आसीत्। व्याख्यातुः अनुसारम् इदानीम् अग्रे पश्यामः। किं कथयति पश्यन्तु। अट् प्रत्याहारः नाम एकम् एकम् अपि तत्र अट् कुप्वाङ्नुं व्यवाये इत्यत्र अट् कुप् कु पु आङ्नुम् इति एतान् सर्वान् अपि क्रमशः परिचाययति। कथयति अट् प्रत्याहारः नाम अट् इति कश्चन एकः प्रत्याहारो भवति। सम्यक्। अग्रे उच्यते कुकवर्गः, कुहुकवर्गः। तद् अस्माभिः ज्ञायते, अणुदितसवर्णस्य इति सूत्रपठनवेलायां पठितमेव। ततः पुष्पवर्गः, तदपि वयं जानीमः। कथयति अट् च कुश्च पुश्च आङ् च नुं च अट्कुवाङ् नुमः विग्रहं प्रदर्शयति। तैः कैः अट्कुप्वाङ् नुम्भिः एवं विग्रहः कर्तव्यः। व्यवधानम् एवं खलु, अट्कुप्वाङ्नुं व्यवायः, व्यवायो नाम व्यवधानं। तस्मिन् सत्यपि तस्मिन् व्यवधाने सत्यपि, व्यवधानं च केषाम्? अट् प्रत्याहारस्थाः वर्णाः ते कूकवर्गः, पूपवर्गः, आङ् अर्थात् आङ् इति उपसर्गः, नुम् इति च तत्र विविधैः सूत्रैः अथवा अष्टाध्याय्यां कश्चन आगमविशेषः विधीयते। विविधैः सूत्रैः विधीयमानः कश्चन आगमः प्रयोगे स्फुटीभविष्यति विषयः। कथयति तस्मिन् सत्यपि नाम अस्मिन् व्यवधाने सत्यपि रसाभ्यां परस्य नस्य णत्वं स्यादित्यर्थः। नाम रेफात् परतः अथवा षकारात् परतः विद्यमानः यः नकारः तस्य नकारस्य स्थाने णत्वं भवति, णकारादेशो भवति इति अर्थः। इति सूत्रस्य अर्थः। यद्यपि मूले यः सूत्रार्थः उक्तः सोऽपि द्रष्टव्यः अस्ति, परन्तु मूले उक्तं सूत्रार्थं पूर्णतया तत्र अवगन्तुम् अस्माकं ततः पूर्वं येषु विचारेषु स्पष्टता अपेक्षिता अस्ति तान् विचारान् आदाय पुरतः स्थापयन् अस्ति ग्रन्थकारः। एवं खलु। तर्हि अग्रे कथयति अत्र अडादिभिः समस्तैः व्यवधानं रामेण इत्यादि लक्ष्ये क्वापि असभावितं, प्रायः असम्भावितम् इति अत्र स्यात्। अत्र अनुस्वारः लुप्तः वा अथवा मध्ये मकारः लुप्तः वा इति मे भाति। अतः अत्र यदि भवतामपि
पुस्तके एषः पाठदोषः वर्तते तर्हि तत्र सङ्गतिः कर्तव्या, विनानुस्वारं तु सङ्गतिः चिन्तनीया। अस्तु, तर्हि पुनः पङ्क्तिं पठामि। अत्र अडादिभिः समस्तैः, नाम अडादयः अट् अट् कु पु अट् कुः पुः आङ् नुम् एते ये सन्ति, तैः समस्तैः नाम समग्रैः नाम सर्वैः कति सन्ति? अट् कु कुः पुः आङ् नुम्, पञ्च सन्ति। पञ्चस्वपि अटि कति सन्ति पश्यन्तु। अयोण् इत्यस्य अकारादारभ्य हैवरट् इत्यस्य रेफं यावत्। कूकवर्गे पञ्च सन्ति, पूपवर्गे पञ्च सन्ति, पुनः आङ् एकः अस्ति, नुम् एकः वर्तते। नुम् एवं खलु। तर्हि एतैः समस्तैः नाम एतावन्तः ये सन्ति तैः समग्रैः व्यवधानं रामेण इत्यादिलक्ष्ये क्वापि असम्भावितं, नाम एतादृशं व्यवधानं क्वापि न लभ्यते। कीदृशं व्यवधानं? यत् एतैः सर्वैः युगपत् व्यवधानं स्यात् इति विवक्षा अस्ति व्याख्यातुः। तादृशं लक्ष्यं नैव किमपि अस्माकं प्रस्फुटितं स्यात्, तादृशम् उदाहरणं किमपि न स्यात् यत्र रेफस्य नकारस्य च मध्ये अथवा षकारस्य नकारस्य च मध्ये तत्र तन्नाम एतैः सर्वैः युगपत् कृतं स्यात्, तथा न भवति। एतेषु कैश्चिद् व्यवधानं कृतं भवति, कैश्चिद् न कृतं भवति। यथा रामेण, तत्र मूलस्थितिः का? रामेण। तत्र पश्यन्तु, रेफनकारयोः मध्ये तत्र कैः कतिभिः? आकारेण, मकारेण, एकारेण, त्रिभिः एव व्यवधानं कृतं वर्तते। किं तत्र अट् कुप्वाङ् नुम् एते सर्वेपि तत्र मध्ये सन्ति वा? रेफनकारयोः मध्ये न खलु। तदेव कथयन्नस्ति, समस्तैः व्यवधानं रामेण इत्यादि लक्ष्ये क्वापि असम्भावितं, न कुत्रापि तद् असम्भावितमेव। क्वापि तादृशम् उदाहरणं न लभ्यते यत्र एतैः सर्वैः अपि अट् कुप्वाङ् नुम्भिः युगपत् व्यवधानं कृतं भवति। तादृशं न क्वापि दृश्यते। एवं खलु। ततः कथयति, एकैकव्यवायेऽपि इति व्याख्याने तु रामेण इत्यादौ अव्याप्तिः एवम्। इदानीम् अग्रे किं कथयितुम् इच्छति यतया पङ्क्त्या तदहं वदामि सरलतया। पूर्वं तु किमुक्तं? नाम एतैः सर्वैरपि व्यवधानं क्वचित् कृतं स्यात्, एतादृशम् उदाहरणं भोः न क्वापि लभ्यते। एवं किल। तत्रैव उच्यते, इदानीम् उच्यते एतेषु केवलेन एकेन एव व्यवधानं कृतं स्यात् क्वचित्। व्यवायेऽपि इति व्याख्याने तु नाम एकेन व्यवधानं कृतं स्यात् यदि एवं कथयामः तर्हि तु रामेण इत्यादिषु कदापि णत्वमेव न भविष्यति वा न वा? आम्, एतेषु केनचन एकेन एव व्यवधानं क्वचित् कृतं स्यात् इति भवितुम् अर्हति, क्लेशो नास्ति। परन्तु यदि एवं अत्र व्याख्यानं कुर्मः, किं नाम एतेषु केवलेन एकेन एव तत्र व्यवधानं कृतं स्यात्, अटि अ चेत् अकारेण एव व्यवधानं स्यात्, द्वितीयः न स्यात् तत्र कोऽपि। कवर्गे ककारेण एव व्यवधानं स्यात्, द्वितीयः न स्यात् कोऽपि। यदि एवं व्याख्यानं कुर्मः तर्हि तु तत्र रामेण इत्यत्र अव्याप्तिः सर्वथापि, नाम तत्र णत्वमेव न भविष्यति। कुतः? यतोहि तत्र केवलेन एकेन नाम अट्कुवाङ्नुषु विद्यमानाः ये वर्तन्ते तेषु केवलेन एकेन एव अत्र णत्वं कृतमस्ति इति नास्ति खलु, वा न वा? अतः अत्र तु त्रिभिः व्यवधानं कृतम् अस्ति। अतः एवम् अत्र प्रकृते एवमपि व्याख्यानं न कर्तुं शक्नुमः। कस्य?
अट्कुवाङ्नुं व्यवाये नाम एतेषु विद्यमानेषु एकेन एकेन व्यवधानं कृतं यत्र भवति तत्र एव रेफात् परस्य अथवा षकारात् परस्य नकारस्य णत्वं भवति इति। तथा चेत् रामेण इत्यादिषु तु कदापि णत्वं न भविष्यत्येव, यतः अत्र केवलेन एकेन न त्रिभिः व्यवधानं कृतं वर्तते इत्यर्थः। अव्याप्तिः स्यात्, लक्षणस्य अव्याप्तिः स्यात्। एवं खलु, लक्ष्ये लक्षणस्य प्रवृत्तिः यदि न भवति तर्हि सा अव्याप्तिः इत्युच्यते, सः कश्चन दोषः। एवं खलु। अग्रे कथयति, यथा सम्भवं मिलितैः व्यवाये अपि इति व्याख्याने तु नराणाम् इत्यादौ एकमात्रव्यवधाने णत्वं न स्यात् इति। यदि एवं कथयामः, किं कथयामः, यथा सम्भवं मिलितैः व्यवाये अपि नाम एतैः यथा सम्भवं मिलितैः, एवं खलु, नाम एतेषु ये एते अट्कुवाङ्नुमः एते ये वर्तन्ते, एतैः यथा सम्भवं नाम द्वित्राः क्वचित् यदा मिलिताः भवन्ति, द्वित्राणां मेलने सत्येव, द्वित्राणां मेलनपरं यद् व्यवधानम् अस्ति तादृशव्यवधाने सत्येव, इतोपि सरलतया कथयामि, यदि रेफण्णकारयोः मध्ये अवरतः द्वित्राः एते भवेयुः, अवरतः नाम न्यूनातिन्यूनं द्वित्राः एते भवेयुरेव, एवं खलु। अतः तथापि यदि व्याख्यानं कुर्मः तर्हि तु नराणाम्, अत्र पश्यन्तु, एकेन एव मध्ये अचा अथवा अटा व्यवधानं कृतम् अस्ति। नराणाम् इति वस्तुतः मूलस्थितिः भवति, तर्हि रेफात् परतः कः वर्णः, नकारात् परतः कः वर्णः, रेफः, क्षन्तव्यः, रेफात् परतः कः वर्णः, आकारः, ततः परतः कः वर्णः, नकारः। तर्हि प्रकृते एकेन आकारेण एव रेफनकारयोः मध्ये व्यवधानं कृतम् अस्ति, एवं खलु। तथा चेत् प्रकृते अपि नकारस्य णत्वं नैव स्यात् इति। कुतः? यथा द्वित्राणाम् अवरतः तत्र मेलनपूर्वकं व्यवधानं स्यात्, यथा रामेण इत्यत्र वर्तते आ अस्ति, ए म अस्ति, ए अस्ति, परन्तु अत्र तु एकेन एव व्यवधानं कृतम् अस्ति। तर्हि भोः एवमपि व्याख्यानं न कर्तुं शक्यते, तर्हि किं कर्तव्यं तदेव कथयति अग्रे। अतः अडादिभिः व्यस्तैः यथा सम्भवमिलितैश्च इत्युच्यते। व्यवाये अपि इति व्याख्येयम्, अडादिभिः व्यस्तैः नाम पृथक् पृथक् असमस्तैः, एतेषु विद्यमानेन केनचिन एकेन व्यवधानं कृतं भवतु अथवा द्वाभ्यां वा त्रिभिः वा, एवं खलु। अपि च किमुक्तं, यथा सम्भवं मिलितैश्च इति, नाम एते यथा सम्भवं मिलिताः अपि भवितुम् अर्हन्ति, एवं खलु। यथा सम्भवं मिलिताः नाम क्रमशः एव एतेषां मध्ये व्यवधानम् अपेक्षितम् इति न, अग्रे पृष्ठे अपि एते भवितुम् अर्हन्ति, एवं खलु। यथा रामेण इत्यत्रैव पश्यन्तु, रामेण इत्यत्रैव पश्यन्तु, र अनन्तरम् आ अस्ति, पुनः म अस्ति, पुनः ए अस्ति, एवं खलु। ए तु अटि अन्तर्भवति, तर्हि कथं तस्मात् पूर्वं पु अर्थात् पवर्गस्य मकारः आगतः इति चेत् सः नियमः नास्ति अत्र। यथा सम्भवं मिलितैः, अग्रे पृष्ठे भवन्तु अथवा एतेषु केनचन एकेन एव व्यवधानं कृतं भवतु अथवा द्वित्रैः व्यवधानं कृतं भवतु, द्वित्रैः व्यवधानं कृतं भवति तदपि क्रमशः भवतु इति नास्ति, इतस्ततः।
पवर्गस्थः कश्चन वर्णः पूर्वं भवितुम् अर्हति, कवर्गस्थः अनन्तरं भवितुम् अर्हति, अटप्रत्याहारस्थः ततः अपि परं भवितुम् अर्हति, अथवा क्रमेणापि भवितुम् अर्हति। तद् उदाहरणे कथं स्थितिः अस्ति तदनुगुणम् अस्माभिः द्रष्टव्यम्। अतः एवं रीत्या व्याख्यानं कर्तव्यम्। एतादृशः एव सूत्रार्थश्च अस्माभिः मूले अपि द्रक्ष्यते। परन्तु ततः पूर्वम् अग्रे किमस्ति कथयन् इति पश्यामः। कथयति अतः अडादिभिः एवम् अग्रे आगच्छन्तु। एवञ्च क्षुब्धादिषु च इति णत्वनिषेधसूत्रे क्षुब्धादिषु च इति एकं सूत्रम् अग्रे पठिष्यते। तत्र तादृशाः शब्दाः पठिताः येषु शब्देषु प्राप्तस्य णत्वस्य बाधः भवतु। सर्वाणि निमित्तानि सन्ति। णत्वप्रकरणे पठितैः सूत्रैः तत्र णत्वं प्राप्यमाणं भवत्येव, परन्तु प्रकृतसूत्रेण परन्तु क्षुब्नादिषु तत्र तादृशाः शब्दाः पठिताः, अत्र णत्वं न भवतु। तद् अग्रे स्पष्टीभविष्यति। परन्तु अत्र किं कथयन् अस्ति तत् पश्यन्तु। एवञ्च क्षुब्नादिषु च इति णत्वनिषेधसूत्रे क्षुब्धशब्दपाठः अर्थवान् इति। एवं खलु, नाम यथासम्भवं मिलितैः अथवा व्यस्तैः वा इति खलु उक्तम्। एवं खलु, अतः तदेव अतः एव तत्र क्षुब्धशब्दः यः उक्तः सः अर्थवान् भवति। तत्र क्षुब्ध इत्यत्र पश्यन्तु, तस्य आनुपूर्वीं पश्यन्तु। क ष उ भ न। तर्हि षकारनकारयोः मध्ये कति वर्णाः सन्ति? षकारः, उकारः, भकारः। क्षन्तव्यः, क्षुब्धः उकारः भकारः च, एतद् वर्णद्वयं वर्तते। तर्हि अत्रापि यथासम्भवं मिलितैः, नाम कथञ्चिदपि अत्र अट्कुवाङ्मम् इत्येतैः व्यवधानं कर्तुं शक्यते। ततः च अत्र वर्णद्वयं वर्तते। अतः अत्र णत्वं प्राप्यमाणं स्यात् इति कृत्वा एव ऋषिणा पाणिनिना क्षुब्धादिगणे एतस्य क्षुब्धशब्दस्य पाठः कृतः। एवं खलु, अतः प्रकृते क्षुब्धशब्दः यः वर्तते तस्य पाठः अर्थवान् भवति, नाम अर्थयुक्तः भवति इत्यर्थः। अन्यथा तत्र यदि णत्वस्य प्राप्तिरेव न स्यात् तर्हि णत्वात् रक्षितुं सः शब्दः किमर्थं क्षुब्नादिगणे पठनीयः? वैयर्थ्यं खलु। अतः नाम यथासम्भवं मिलितैः व्यस्तैः वा वर्णैः व्यवधाने सति णत्वं भवितुम् अर्हति इत्यत्र इति वयं स्वयं मनसा परिकल्प्य अट्कुवाङ्नं व्यवाये इत्यस्य अर्थं न कुर्वन्तः स्मः। अत्र आचार्यस्य व्यवहारः प्रमाणम् अस्ति भोः। षकारात् परतः उकारोऽपि अस्ति, भकारोऽपि अस्ति, ततः परतः विद्यमानस्य नकारस्य णत्वं प्राप्यमाणम् आसीत् इति कृत्वा एव खलु तत्र णत्वस्य निषेधार्थं सः पाठः, सः क्षुब्ध इति शब्दः क्षुब्धादिगणे पठितः वा न वा? अन्यथा क्षुब्धादिगणे एव न पठति स्म यदि णत्वस्य प्राप्तिरेव न भवति स्म क्षुब्ध इति शब्दम्। एवमेव अन्येपि शब्दाः तत्र द्रष्टव्याः। अतः सर्वमपि इदम् आचार्यस्य व्यवहारेण एव ज्ञातं भवति यत् तत्र यथासम्भवं मिलितैः व्यस्तैः वा, अर्थात् अट्कुवाङ्मम् इति एतेषु वर्णेषु विद्यमानेन केनचन एकेन वर्णेन वा व्यवधानं वा भवतु, बहुभिः वर्णैः वा व्यवधानं भवतु, मिलितैः अग्रे पृष्ठे स्थितैः वा व्यवधानं भवतु, तदा णत्वस्य प्राप्तिः सम्प्राप्तिः भवत्येव इति एकम् उक्तवान्। नाम एकं प्रामाण्यम् इदं दत्तवान्। अग्रे कथयति स्वरूपाणाम् इत्यादि निर्देशाश्च उपपन्नाः भवन्ति इति। स्वरूपाणाम् एकशेष एकविभक्तः, तत्र स्वरूपाणाम् इत्यत्र णत्वस्य प्रयोगः कृतः।
मूलस्थितिः का भवति? सरूपानां नकारयुक्ता स्थितिः भवति। षष्ठीविभक्तेः बहुवचनं कथं तत्र नकारः लभ्यते? अचिनेण अग्रे ज्ञास्यते। एवं खलु? अतः तत्र सरूपानाम् इत्यत्र पश्यन्तु, रेफ नकारयोः मध्ये कति वर्णाः सन्ति इति यदि वयं पश्यामः तर्हि वयं पश्यन्तः स्मः। रेफात् परतः ऊकारः अस्ति एकः, ततः पकारः अस्ति द्वितीयः, तदनन्तरम् आकारः अस्ति तृतीयः, तदनन्तरं नकारः अस्ति। अतः एतादृशं सूत्रकारस्य व्यवहारं दृष्ट्वा, प्रयोगं दृष्ट्वा ज्ञायते अस्माभिः यत् प्रकृते तत्र व्यस्तैः यथासम्भवं मिलितैः अथवा व्यस्तैः अट्कुवाङ्नुभिः व्यवधाने सत्यपि णत्वं भवत्येव। नाम रेफात् षकारात् च परतः विद्यमानस्य नकारस्य णत्वं भवत्येव यदि तयोः मध्ये एते वर्णाः एकैकशः वा मिलित्वा वा तिष्ठन्ति इति। तदाह नाम एतावन्तं समग्रम् अपि सूत्रकारस्य व्यवहारं सर्वं च सिद्धान्तं बुद्धौ संस्थाप्य आह कथयति कः मूले वृत्तिकारः नाम सूत्रस्य अर्थं कुर्वन् ग्रन्थकारः कथयति। किं कथयति? अटकवर्गे इत्यादिना मूले पश्यन्तु। इदानीं मूले सूत्रार्थं पश्यन्ति चेत् मन्ये सूत्रार्थस्य स्पष्टता भविष्यति। किं कथयति? अट् कवर्गः पवर्गः आङ् नुम् एतैः स्पष्टतार्थम् इति मध्ये स्थापयितुं शक्नुमः। इति एतैः इति नाम इति कैः? एतैः पूर्वं परिगणितः। अट् कवर्गः पवर्गः आङ् नुम्। समीचीनम्। एतैः व्यस्तैः इति उच्यते। एवं खलु? यथासम्भवं मिलितैश्च इति। वा न? एतैः व्यस्तैः अपि च यथासम्भवं मिलितैः नाम एते व्यस्ताः भवन्तु नाम एकैकशः प्राप्ताः भवन्तु अथवा यथासम्भवं मिलिताः भवन्तु। मिलितैश्च व्यवधाने अपि नाम एतेषाम् एतादृशे व्यवधाने सत्यपि रसाभ्यां परस्य नाम रेफात् षकारात् च परस्य नाम परतः विद्यमानः यः नकारः एवं खलु तस्य णः स्यात् समानपदे नाम तस्य नकारस्य स्थाने णकारादेशः भवति समानपदे। तत्र कथयति व्याख्याता पश्यन्तु। समानपदे इति एकपदे इत्यर्थः। समानपदं नाम एकपदम्। अग्रे कथयति व्याख्यातारं पश्यन्तु। अखण्डमेव पदमिह विवक्षितम्। एकपदं नाम अखण्डपदम्। अखण्डपदं नाम असमस्तपदम् इत्यर्थः। सम्यक्। ततः अग्रे कथयति तेन रामनाम इत्यादौ नातिप्रसङ्गः इति। रामनाम इति अस्ति प्रयोगः। तत्र अतिप्रसङ्गो न भवति नाम अस्य सूत्रस्य तत्र अतिव्याप्तिर्न जायते अथवा तत्र अनपेक्षितः प्रसङ्गः अथवा अनपेक्षिता सम्प्राप्तिः अस्य न भवति इत्युच्यते। एवं खलु? पश्यन्तु, रामनाम कथं विग्रहः? रामस्य नाम रामनाम। कः समासः? षष्ठी तत्पुरुषसमासो वर्तते। समीचीनं। षष्ठी तत्पुरुषसमासोऽस्ति इति कृत्वा इदं समस्तपदमिति स्पष्टतया ज्ञायते वा न वा?
समस्तपदं नाम अवरतः पदद्वयं तु तत्र अपेक्षितमेव भवति, पूर्वपदम् उत्तरपदं। तर्हि इदं समानपदं नास्ति, इदं समस्तपदम् अस्ति, अथवा इदम् अखण्डपदं नास्ति, इदं खण्डपदम् अस्ति। सम्यक्। यदि समानपदे इति नोच्येत तर्हि अत्रापि णत्वं स्यात्, यतः रेफः अस्ति आरम्भे, नकारश्च अस्ति, मध्ये अट्कुमाङ्भिः व्यवधानम् अस्ति, रेफात् परतः आ अस्ति, अटि अन्तर्भवति, मकारः अस्ति, पवर्गे अन्तर्भवति, अकारः अस्ति, अटि अन्तर्भवति, तदनन्तरम् अस्ति तत्र नकारः, नाम इत्यस्य नकारः ततः परम् अस्ति। तर्हि तस्य नकारस्य णत्वं स्यात्। एवं चेत् रामनाम इति तत्र अनिष्टः प्रयोगः स्यात्, परन्तु तथा श्रूयते वा? न खलु, रामनाम इत्येव श्रूयते। अतः एतादृशीं सर्वामपि व्यवस्थां बुद्धौ संस्थाप्य आचार्येण तत्र उक्तं समानपदे इति। किञ्च अयम् आरम्भस्थः नियमः णत्वविषये अस्माभिः पठ्यमानः वर्तते। णत्वप्रकरणं महत्प्रकरणमेव अस्ति तत्र अष्टाध्याय्यां। वयम् अष्टमाध्यायस्य चतुर्थस्य पादस्य द्वितीयं पादं पश्यामः यदि, णत्वचर्चा तत्र वर्तते। अग्रे खण्डपदेषु नाम समस्तपदेषु अपि णत्वस्य व्यवस्था उक्ता वर्तते। क्वचित् विकल्पः अस्ति, क्वचित् नित्यं वर्तते, क्वचित् सत्सु सर्वेष्वपि निमित्तेषु णत्वं न भवति, यथा क्षुब्धशब्दः यथा पठितः तद्वत्। एवं खलु। अतः तत्सर्वं कालक्रमेण वयम् अग्रे जानन्तः भविष्यामः। सम्यक्। तर्हि किम् उक्तवान्? रामनाम इत्यादौ नातिप्रसङ्गः इत्युक्तं। समीचीनम्। ततः अग्रे कथयति किमपि, मातृभोगीण इत्यादौ णत्वोपपत्तिस्तु तद्धिताधिकारे वक्ष्यते। एकः प्रयोगः, खप् प्रत्ययान्त नाम तद्धित खप् प्रत्ययः तत्र भवति। मातृभोगीणः इति प्रयोगः सिद्ध्यति। सम्यक्। तत्रापि समस्तपदं नास्ति खलु। मातृति इति मातृति माता इति एकं पृथक् पदं पूर्वपदं, भोग इति उत्तरपदं भवति, तस्मात् खप् प्रत्ययः विधीयते, तस्य ईनादेशः भवति, मेलनेन मातृभोगीन इति साध्यते। वा न वा? तर्हि तत्र कथं णत्वम् इति चेत् तत्तु तद्धिताधिकारे वक्ष्यामः, नाम तद्धितप्रकरणे अस्माभिः विस्तरेण पठिष्यते। यतः तन्मया पूर्वमपि उक्तं, णत्वविषये इदमेव केवलम् इति नास्ति, सद्यः तु आरम्भः एव अस्माभिः णत्व प्रकरणे कृतः वर्तते। नाम णत्वप्रकरणे प्रवेशमात्रं वयं सद्यः आरब्धवन्तः स्मः, पूर्णतया प्रविष्टाः अपि न स्मः। तथापि मध्ये मध्ये व्याख्यातॄणां सा शैली भवति, मध्ये मध्ये बीजानि आरोपयन्तः भवन्ति व्याख्यातारः। एवमपि अस्ति भोः, अग्रे पठिष्यते, तत्प्रकरणे पठिष्यते, तत्प्रकरणे गत्वा स्पष्टीभविष्यति। अतः सद्यः एतादृशसन्दर्भेषु श्रोतव्यं, श्रुत्वा तत् स्थापनीयं, गोपनीयं नाम रक्षणीयं, गुपूरक्षणे बुद्धौ रक्षणीयं, तदा उपस्थिते स्थले तस्य स्मरणं भवति, पौर्वापर्यसम्बन्धः उपस्थितः भवति, पूर्णतया च स्पष्टता जायते। अस्तु। तर्हि मातृभोगिण इत्यत्र कथम् तत्र खण्डपदत्वमपि दृश्यते, नाम अखण्डपदत्वं न दृश्यते, समस्तपदमेव दृश्यते, तर्हि तत्र णत्वं तर्हि कथं? तर्हि तत्र तदेव ऋवर्णः अपि एकः निमित्तभूतः वर्णः भवति णकारस्य। प्रकृते तु रसाभ्याम् इत्येव खलु उक्तम्। अग्रे एकं वार्तिकम् आगमिष्यति, ऋवर्णान्नस्य णत्वं वाच्यं, नाम ऋवर्णात् परतः अपि नकारस्य णत्वं भवति। अतः त्रयः एते निमित्तभूताः भवन्ति। के? रेफः, षकारः, ऋवर्णश्च। सम्यक्। तत्र णत्वं तु
क्षन्तव्यः, नैमित्तिकं तु नकारः एव भवति सर्वदापि णत्वप्रसङ्गे। निमित्तानि त्रीणि, रेफः षकारः ऋकारः, निमित्तं तु एकः एव नकारः। अस्तु, तर्हि मातृबहुगण इत्यत्र विशिष्टा व्यवस्था तु तद्धितेषु एव अस्माभिः सम्मुखीकरिष्यते। तत्र सद्यः तद्धितविषयकं ज्ञानं पूर्वमपेक्षितम्, अन्यविधः अपि व्यवस्थाः महत्यः ज्ञातव्याः सन्ति इति कृत्वा मयापि सद्यः तथा विस्तरेण अत्र नोच्यते, यतः तत्र इतोपि पूर्वं ज्ञातव्यं बहु अस्ति। तच्च सद्यः व्याख्यात्रापि नोक्तम्, अतः मयापि नोच्यते। समीचीनं। तर्हि तत्र एकैकस्य उदाहरणमपि वयं द्रष्टुं शक्नुमः। तत्र अटा व्यवधानं यदा भवति कृतं तदा रामेण इति रूपं स्वीकर्तुं शक्नुमः, इति प्रयोगं स्वीकर्तुं शक्नुमः। तत्र हरणं, किरिणा, गुरुणा, कुरुणा, गुरुणा, एतत् बहूनि रूपाणि सन्ति, तानि तत्र स्वीकर्तुं शक्यन्ते। एवमेव कवर्गेण व्यवधानं, यथा गर्गेण, तत्र मध्ये कवर्गोऽपि अस्ति। अट् कुप्वाङ्नुम् इति अस्ति खलु, कवर्गेण कु कु इति स्वीकृतं चेत् कवर्गोऽपि तत्र अस्ति। गर्गेण, अर्घेण, गर्गेण इत्यत्र गर्गशब्दस्य तृतीया विभक्तिः भवति, तत्र गकारेण अपि व्यवधानमस्ति। अतः कवर्गेणापि व्यवधाने सति इदम् उदाहरणमपि स्वीकर्तुं शक्यते। नाम अन्येपि तत्र वर्तन्ते, परन्तु कवर्गस्थोऽपि तत्र वर्णः वर्तते, अतः गर्गेण इत्यपि तत्र उदाहरणं। समीचीनं। पवर्गस्य उदाहरणं तु रामेण, रामाणाम् इत्यपि भवति। यथा पवर्गस्थः मकारः रामेण इत्यत्रापि मध्ये वर्तते, रामाणाम् इत्यत्रापि वर्तत एव। एवं किल। ततः आङ्ः उदाहरणम् इदानीं कथयन्नस्ति व्याख्याता। यद्यपि मूले न चर्चितं, मूले तु अन्यविधः चर्चा एव आरप्स्यते। समीचीनम्। अपि च एतावता सूत्रार्थः ज्ञातः, अतः पूर्वमेव इदमपि बुद्धौ स्थापयन्तु। अहं च अत्रैव कथयन्नस्मि। तत् किमिति चेत् वयं क्व स्मः? वयं रामशब्दस्य द्वितीयविभक्तेः बहुवचने स्मः। किं रूपं साधितमस्ति? रामान्। तत्रापि णत्वं प्राप्तमस्ति। किं निमित्तं? रेफः निमित्तम् अस्ति। नैमित्तिकं किं? नैमित्तिकः कः? नकारः। तयोः मध्ये, नाम रेफनकारयोः मध्ये कैः व्यवधानं कृतमस्ति इति चेत् आकारेण, अर्थात् रेफोत्तरवर्तिना आकारेण, ततः मकारेण, तदनन्तरम् आकारेण, एतैः वर्णैः व्यवधानं कृतं वर्तते। समीचीनं। तत्र णत्वं प्राप्तमस्ति येन अट्कुमाङ्नं व्यवायेऽपि इत्यनेन, परन्तु तस्य निवृत्तिः अचिरेण वक्ष्यते। ततः पूर्वम् अस्माभिः अट्कुमाङ्नम् इति सूत्रे ये सैद्धान्तिकाः सन्ति विचाराः, ते सन्ति श्रोतव्याः। समीचीनं भवतु। तर्हि तत्र अग्रे कथयति न। तर्हि मया भवतां पुरतः अटा व्यवधानस्य एकम् उदाहरणं दर्शितं, क्वर्गेण व्यवधाने सति णत्वस्य उदाहरणं गर्गेण इति दर्शितं। पवर्गेण व्यवधाने सति रामाणां रामेण इति दृष्टमेव। आङ् व्यवधाने सति कथयति अग्रे। किं कथयति पश्यन्तु, व्याख्यातारं पश्यन्तु। आङ् व्यवधाने पर्याणद्धम् इत्युदाहरणम् इति कथयति। तत्र यदुदाहरणमस्ति तत् किं? पर्याणद्धम् इति। एवं किल। तत्र अस्य रूपसिद्धिमादौ पश्यन्तु। अत्र आदौ परि, अत्र पदत्रयं भवति। परि इति द्वितीयं पदम् आ, तच्च आङ्ः सकाशात् लभ्यते आ इति। तृतीयं पदं
नद्धं किं भवति नद्धम् इति तत्र मूलतः धातुः भवति णः बन्धने इति धातुः णः इति तत्र णः इत्यत्र यः णकारः भवति सः णोपदेशः धातुः नाम णादिः धातुः भवति उपदेशावस्थायां तत्र विद्यमानस्य णकारस्य णोनः इति अपि एकं सूत्रं वर्तते तेन नकारादेशः भवति नः क्ता हकारस्य ढकारादेशः भवति होढः न ढ तकारस्य धकारादेशः भवति नैव तत्र नः नद्धम् इति खलु मया उक्तम् एवं तत्र नाम तदेव नः क्तप्रत्यये परतः सति तदेव तत्र तकारस्य धकारः भवति ढकारः यः हकारः यः वर्तते तस्य ढकारः भवति ततः तत्र तस्य ढकारस्य दकारत्वेन श्रवणं भवति सर्वान्ते अतः एव न द ध न द ध नद्ध इति रूपं भवति अस्तु विशेषेण काचित् प्रक्रिया अत्र अग्रे ज्ञास्यते कृत्सु ज्ञास्यते नाम कृदन्तप्रकरणे ज्ञास्यते सद्यः नः इति धातोः क्तान्तं रूपं यद् भवति तद् नद्ध इति रूपं भवति इति बुद्धौ स्थापयामः तर्हि त्रीणि रूपाणि अत्र सन्ति पुनः त्रीणि पदानि अत्र सन्ति समस्तपदमिदं भवति किं पर्याणर्थं कानि परि इति आङ् इति नद्ध इति आङ् अवशिष्यते सम्यक् परि आ इत्यनयोः यण भवति यणसन्धिः भवति पर्यानद्ध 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 इत्यवस्थायां तत्र रेफ नकारयोः मध्ये आ इति पदेन व्यवधानं कृतं वर्तते अथवा आङा व्यवधानं कृतं वर्तते तस्मिन् नाम तेन आङा व्यवधाने सत्यपि नकारस्य णत्वं भवतु तदर्थं प्रकृतसूत्रे आङ्ग्रहणं क्रियते इत्युच्यते अतः परि इत्यस्य यः रेफः नः इत्यस्य च यः नकारः अनयोः उभयोः मध्ये यद्यपि इकारेणापि परि इत्यस्य इकारेणापि व्यवधानं कृतं वर्तते परन्तु आङः सकाशाल्लब्धः यः आ इति तेनापि यदि व्यवधानं कृतं भवति तदापि अत्र णत्वं भवतु इति एतदर्थं तत्र प्रकृतसूत्रे कस्मिन् सूत्रे अट्कुवाङ्नं व्यवायेपि अट्कु पु आङ् इति खलु उक्तम् आङः ग्रहणं कृतं वर्तते अतः पर्याणद्धमित्यत्र णत्वं भवति इत्यर्थः अग्रे कथयति इह आङ्ग्रहणाभावे तु नाम यदि प्रकृतसूत्रे कस्मिन् सूत्रे अट्कुवाङ्नं व्यवायेपि इत्यस्मिन् सूत्रे यदि आङ्ग्रहणं न क्रियेत ग्रहणमत्र न करोति यदि ग्रन्थकारः तर्हि आङ्ग्रहणाभावे तु उपसर्गादसमासेऽपि इत्यत्र तद् अननुवृत्त्या नाम उपसर्गादसमासेऽपि इत्यत्र तस्य अनुवर्तनं न स्यात् आङ्ग्रहणाभावे णत्वं न स्यात् नाम णत्वस्य सम्प्राप्तिः न स्यात् इति सम्यक् नाम यदि प्रकृतसूत्रे आङः ग्रहणं न क्रियते तर्हि आङः अनुवर्तनम् अत्र न स्यात् क्व उपसर्गादसमासेऽपि आङ्ग्रहणाभावे यतः तत्र आङ् एव नास्ति तर्हि ततः आङ् अत्रापि कथम् अनुवर्तेत क्व उपसर्गादसमासेऽपि णोपदेशस्य इत्यस्ति सूत्रम् अत्र अवधानेन श्रोतव्यं पर्याणद्धम् इत्यत्र यद्यपि साक्षात् अट्कुवाङ्नं व्यवायेपि इत्यनेन णत्वं न भवति णत्वं केन भवति
उपसर्गादसमासेऽपि इत्यनेन णत्वं भवति। एवं खलु। तर्हि तत्र तेन णत्वं यदि वक्तव्यं, कुतः तेन णत्वं वक्तव्यं? यतः परि आ नद्ध इति मया उक्तं खलु, पदत्रयेण एकं समस्तपदं निर्मितम् अस्ति। तर्हि यदि एभिः त्रिभिः पदैः अथवा एषु त्रिषु पदेषु प्रथमे पदे अस्ति तत्र निमित्तं रेफः, तर्हि अत्र समानपदत्वं तु नास्ति एव। समानपदत्वं यदि नास्ति तर्हि तु सर्वथा एव अडकुवाङ्मं व्यवायेपि इत्यनेन णत्वं कर्तुं न शक्यते खलु। तर्हि निश्चयेन अन्येन सूत्रेण तत्र णत्वं वक्तव्यम्। अन्यत् सूत्रं किं? तद्भवति उपसर्गादसमासेऽपि णोपदेशस्य। तेन किमुच्यते? समासेऽपि असमासेऽपि उपसर्गात् परतः यदि कश्चन णोपदेशः धातुः, नाम मूलावस्थायां णोपदेशः, नाम णादिः कश्चन धातुः, तस्यापि नकारस्य णत्वं भवतु इति तेन उच्यते। परन्तु प्रकृते वयं पश्यामः, परि आ नद्ध इत्यत्र णोपदेशः धातुः अस्ति, सत्यं। णोनः इत्यनेन तस्य णकारस्य नकारोपलब्धः वर्तते, सत्यं। परन्तु अत्र विद्यमानस्य नकारस्य णत्वम् उपसर्गादसमासेऽपि णोपदेशस्य इत्यनेनापि कर्तुं न शक्येत। कुतः? यस्मिन् रेफः वर्तते उपसर्गे परि इत्यत्र, यत्र च नैमित्तिकभूतः वर्तते नकारः नद्ध इत्यत्र, तयोः मध्ये आङ् आ नाम भिन्नेन केनचन पदेन व्यवधानं कृतं वर्तते। आङ् आ व्यवधानम् अस्ति। तथा चेत् णत्वं न स्यात्। आम्, अट्कुवाङ्मम् इति सूत्रे पठितः यः आङ्, सः अनुवृत्तितया अत्र यदि स्वीक्रियेत, क्व उपसर्गादसमासेऽपि णोपदेशस्य, सम्यक् अनुवृत्तिपरतया अत्र स्वीकृत्य ततः सूत्रार्थः क्रियेत यद्भोः उपसर्गस्थात् निमित्तात् अनन्तरं विद्यमाने पदे यः नकारः, तस्य नकारस्य णत्वं भवति यदि मध्ये तत्र आङ् आ व्यवधानं कृतं भवति तर्हि अपि। एवं खलु। अन्येन केनापि व्यवधानं कृतं चेत् चिन्ता नास्ति, परन्तु आङ् आ व्यवधानं कृतमस्ति चेदपि णत्वं भवतु। एतदर्थं तत्र आङ् अनुवृत्त्यर्थं तत्र आङ् ग्रहणं पठनीयम् इति कथयति। अतः एव उपसर्गादसमासेऽपि णोपदेशस्य इत्यनेन अत्र णत्वं भवति। क्व पर्याणत्थम् इत्यत्र, सम्यक्। अतः पर्याणद्धम् इत्यादिषु आङ् आ व्यवधाने सत्यपि अट्कुवाङ्मम् इत्यत्र आङ् ग्रहणं क्रियते इति उच्यते। विशेषस्तु उपसर्गादसमासेऽपि णोपदेशस्य इति सूत्रपठनसमनन्तरमेव ज्ञास्यते, अथवा सामान्येन अधुनैव वयं पूर्वमेव उपसर्गादसमासेऽपि णोपदेशस्य इत्यस्य सूत्रस्य अर्थावगमनम् ईषद्वा कुर्यामः, तर्हि अत्र पूर्णतया स्पष्टता अस्माभिः कर्तुं शक्या। समीचीनम् इति कश्चन विचारः। अग्रे कथयति, ननु अड्व्यवाये इत्येवात्र णत्वं भविष्यति। क्व पर्याणत्थम्। तत्र उच्यते, भोः अड्व्यवाये, ततः अड्व्यवाये अडाव्यवधाने सति इत्यस्यैव अनुवर्तनं स्वीक्रियते चेदपि यत्र णत्वं सिद्ध्यत्येव खलु। यतः आङ् किम् अवशिष्यते? आ खलु अवशिष्यते, सः तु अटि अन्तर्भवत्येव खलु। मानव तत्र ह्रस्वद्वारा दीर्घस्यापि ग्रहणं भवति। आङ् सकाशात् लब्धः आ इति दीर्घभूतः एव वर्तते। अतः तादृशेन दीर्घेण यदि व्यवधानं कृतं भवति तदा अपि तत्र णत्वं सेत्स्यति एव खलु। अतः किम् आङ् ग्रहणेन, तदेव अस्यां पङ्क्तौ कथयति। पश्यन्तु पुनः, ननु अड्व्यवाये इत्येवात्र णत्वं भविष्यति किम् आङ् ग्रहणेन इत्यतः पदव्यवायेऽपि इति
मूले उक्तम् अस्ति समाधानं। तच्च वयम् अग्रिमपाठे पठिष्यामः। एतावन्तं विषयं पठितम् अद्य, श्रुतं च अद्य बुद्धौ संस्थापयामः। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अस्माकं क्रमे अजन्तपुल्लिङ्गप्रकरणस्यास्य 15 एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।